अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। सर्वादौ नववर्षस्य भवद्भ्यः सर्वेभ्यः अपि शुभकामनाः। साम्प्रतं प्रमुखवार्ताः। देशे अथ सकले अपि विश्वे सोत्साहं समाचरितं गतं नववर्षस्य स्वागतं। सर्वत्रैव अस्ति उत्साहपरं वातावरणम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः प्रदत्तवती देशवासिभ्यः शुभकामनाः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य स्किलिंग फॉर एआई रेडिनेस इत्याख्ये कार्यक्रमे भवेत् सम्मिलिता। स्किल द नेशन चैलेंज इत्याख्यम् अभियानं कुर्यात् तस्य शुभारम्भम्। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्यां 50तमस्य प्रगत्युपवेशनस्य कृतवान् अध्यक्षतां। पञ्चराज्येषु मार्ग विद्युत् कृष्णाङ्गार सन्निभानां महत्वपूर्णावसंरचना परियोजनानां समाचरितं गता समीक्षा मन्त्रणा। केन्द्रीय मन्त्रिमण्डलेन महाराष्ट्रे सुदीर्घ राजमार्गपट्टिकायाः निर्माणाय प्रदत्ता स्वीकृतिः। तावत् ओडिशा राज्यस्य जनजातीय जनपदेभ्यः राष्ट्रीय राजमार्ग 326 इत्येतस्य अपि विस्तृतीकरणाय मन्त्रिमण्डलेन प्रदत्ता अभिस्वीकृतिः। पश्चिमबंगाले SIR इत्येतस्यां प्रक्रियायां वञ्चितवर्गेभ्यः प्रमाणपत्राणि अभिलक्ष्य निर्वाचनायोगेन प्रकाशितः महत्वपूर्णः निर्देशः। राज्यप्रशासनपक्षतः 13,000 समूहेभ्यः प्रकाशितं गता विशिष्ट श्रेणीपण अधिसूचना। साम्प्रतं वार्ताः विस्तरेण। भारतं समेत्य सम्पूर्णे अपि विश्वे नववर्षस्य उत्साहपरः उत्सवः समाचरितं गतः। नववर्षम् उपलक्ष्य राष्ट्रपतिपदासीना द्रौपदी मुर्मुः देशवासिभ्यः शुभकामनाः प्रदत्तवती। नववर्षावसरे महानगराणि समेत्य लघु लघु क्षेत्राणि यावत् विभिन्नेषु स्थलेषु प्रभूतसंख्यायां जनाः सोत्साहं नववर्षस्य स्वागतं कृतवन्तः। अत्रान्तरे दिल्ली, मुम्बई, कोलकाता, चेन्नई, बेंगलुरु सन्निभेषु विभिन्न वर्णप्रकाशसज्जितेषु स्थलेषु सांस्कृतिककार्यक्रमाः अपि आयोजितं गताः। तत्रैव धार्मिकस्थलेषु अपि विशेष प्रार्थनार्चना पुरस्सरं जनाः नववर्षस्य शुभारम्भं कृतवन्तः। अत्रान्तरे सामाजिकसञ्जालपटलेषु अपि जनाः आशासङ्कल्प सुष्ठु भविष्यस्य शुभकामनाभिः समं नववर्षस्य स्वागतं कृतवन्तः। प्रधानमन्त्री नरेन्द्र मोदी स्वीये सामाजिके सञ्जालपटले X इत्यत्र INSV कौण्डिन्य इत्येतस्य भारतीय नौसेनायाः नौकायनपोतसमूहस्य एकं छायाचित्रं संविभाजयन् समूहाय नववर्षस्य शुभकामनाः प्रदत्तवान्। प्रधानमन्त्री X इत्यत्र लिखितवान् यत् INSV कौण्डिन्य इत्येतस्मात् समूहात् छायाचित्रं सम्प्राप्य अतीव प्रसन्नः अस्मि। समूहस्य उत्साहं दृष्ट्वा भृशं मोदमनुभवामि। यथा वयं 2026तमस्य वर्षस्य स्वागतार्थं सज्जिताः स्मः, गहनसमुद्रे स्थिताय INSV कौण्डिन्य इत्येतस्मै समूहाय मम पक्षतः विशेषतः शुभकामनाः। समूहस्य भविष्यगता यात्रा अपि प्रसन्नता सफलता समन्विता भवेत्। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी गतदिने प्रगति प्रोएक्टिव गवर्नेंस एंड टाइमली इम्प्लिमेंटेशन इत्येतस्य 50तमस्य उपवेशनस्य अध्यक्षतां कृतवान्। एतदुपवेशनं केन्द्रस्य राज्यानां च मिथः सहयोगार्थं प्रविध्याधारितनिरीक्षणार्थं सुशासनार्थं च वर्षदशकपरायां सुदीर्घयात्रायां महत्वपूर्णं पदक्षेपरूपं कथ्यमानम् अस्ति। प्रधानमन्त्रिणः नेतृत्वे प्रगति इत्याख्येन पटलेन दृढपरिणामाणां परिवर्तनक्रमे विशिष्टा भूमिका निभालिता अस्ति। उपवेशनस्य अवधौ प्रधानमन्त्री
मार्ग जल रेल विद्युत संसाधन कृष्णांगार क्षेत्र संबद्धानां पंच प्रमुखानां आधारभूत संरचनाधृतानां परियोजनानां समीक्षणं कृतवान्। एताः परियोजनाः पञ्चराज्येषु प्रसृताः सन्ति, येषां व्ययः आहत्य 40,000,000,000 अस्ति। प्रधानमन्त्री तत्रैव समयबद्धे क्रियान्वयने अथ परस्परं समन्वये विशेषम् अवधानं कर्तुं विषयम् उपस्थापितवान्। एतेन सहैव पीएम श्री योजनायाः समीक्षाक्रमे प्रधानमन्त्री उक्तवान् यत् एषा योजना भविष्यार्थं संकल्पमानायै विद्यालयीय शिक्षायै राष्ट्रियमानकत्वे प्रतिष्ठिता भवेत् इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मू वर्या अद्य राष्ट्रपति भवने स्थिते सांस्कृतिक केन्द्रे स्किलिंग फॉर एआई रेडिनेस इत्याख्ये कार्यक्रमे सम्मिलिता भवेत्। कौशल विकासोद्यमिता मन्त्रालयेन एतत् आयोजनं क्रियते। स्किल द नेशन अर्थात् राष्ट्रं कौशलयुतं कर्तुं यत् समाह्वानं कल्पितं गतमस्ति तस्य अभियानस्य शुभारम्भः अत्र जायेत। कार्यक्रमे केन्द्रीयमन्त्रिणौ धर्मेन्द्र प्रधानः जयंत चौधरी च सम्मिलितौ भवेताम्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां गतदिने 25 वर्षस्य अन्तिमं केन्द्रीय मन्त्रिमण्डलोपवेशनं समाचरितं गतम्। केन्द्रीयमन्त्री अश्विनी वैष्णवः मन्त्रिमण्डलीयोपवेशनस्य सूचनां प्रकाशयन् कथितवान् यत् मन्त्रिमण्डलेन नासिक, सोलापुर, अक्कलकोट मध्ये विशिष्टस्तरीयायाः वीथिकायाः निर्माणाय स्वीकृतिः प्रदत्ता। एषा परियोजना भूयोपि 190 कोटि मूल्यव्ययेन निर्मास्यते। तत्रैव अश्विनी वैष्णवः एतदपि सूचितवान् यत् मन्त्रिमण्डलेन ओडिशा राज्ये अपि राष्ट्रिय राजमार्गस्य विस्तृतीकरणाय अथ सुदृढीकरणाय परियोजनायै अभिस्वीकृतिः प्रदत्ता अस्ति। तत्रैव केन्द्रीयमन्त्री अश्विनी वैष्णवः प्रतिपादितवान् यत् एषा परियोजना अनेकानि बृहन्नगराणि केन्द्राणि च परस्परं संयोजयिष्यति। एतस्मात् पृथक् अश्विनी वैष्णवः प्रधानमन्त्रिणः मोदिनः कार्यकाले समाचरितानाम् आधारभूतसंरचनागतानां क्षेत्राणाम् उपलब्धीनामपि उल्लेखं कृतवान्। कॉरिडोर बहुत इम्पोर्टेंट है। कई बड़े शहरों को और कई बड़े इंडस्ट्रियल सेंटर्स को जोड़ेगा। नासिक, अहिल्यानगर, धाराशिव, शोलापुर, इन सब जिलों को जोड़ेगा। 2 साल में इसका कंस्ट्रक्शन पूरा होगा। 374 किलोमीटर का प्रोजेक्ट है और 19,142 करोड़ रुपीस का इसमें इन्वेस्टमेंट होगा। पश्चिम बंगाल राज्ये गहन पुनरीक्षण क्रमे प्रक्रियाम् आलक्ष्य राजनीतिकः संघर्षः तीव्रतरः जायमानः अस्ति। एतन्मध्ये गहन पुनरीक्षण प्रक्रियायां वंचितवर्गेभ्यः प्रमाणपत्राणि आलक्ष्य निर्वाचनायोगेन महत्वपूर्णः निर्देशः प्रकाशितः अस्ति। आयोगेन स्पष्टीकृतं यत् कलकत्तोच्च न्यायालयद्वारा निरस्तीकृतानि 13,100 ओबीसी इति वर्गीयाणां प्रमाणपत्राणि पुनरीक्षण प्रक्रियायां मान्यानि न भवेयुः। न्यायालयेन तावत् कथितमासीत् यत् 10,200 वर्षतः 24,200 वर्षं यावत् एतेषां समूहानाम् ओबीसी इत्येतस्मिन् वर्गे योजनं प्रक्रियादृशा त्रुटिपूर्णम् आसीत्। तत्रैव भाजपादलम् अनारतम् आरोपान् ख्यापयति यत् राज्यप्रशासनेन मतावाप्तये राजनीतिकप्रभावेण आरक्षणस्य दुरुपयोगः कृतः अस्ति। रक्षामंत्री राजनाथ सिंह अयोध्यानगरे श्रीरामस्य बालस्वरूपस्य प्राणप्रतिष्ठायाः द्वितीये वर्षपूर्त्यवसरे आयोजिते प्रतिष्ठा द्वादशीति समारोहे समुपस्थितः जातः। अत्र अवसरे रक्षामंत्री राजनाथ सिंहः तत्क्षणं देशवासिभ्यः गौरवावहम् आस्थासंवलितं च प्रतिपादितवान्। रक्षामंत्री अयोध्यानगर्याः ऐतिहासिक भूमिकायाः अथ भगवता श्रीरामेण सम्बद्धानां भावनात्मक सम्बन्धानाम् उल्लेखं कुर्वन् कथितवान् यत् एषा धरा सैव धरा अस्ति या हि सुदीर्घकालं यावत् स्वीयाराध्यस्य प्रतीक्षां कृतवती। देवियों सज्जनों, आज का दिन हम सभी के लिए अत्यंत, मैं मानता हूं कि गौरव का क्षण है और वह ऐतिहासिक क्षण जब भगवान श्री रामचंद्र ने स्वयं अवध की धरती पर पुनः अपने भक्तों को दर्शन देने का समय निश्चित किया था
उसके 2 वर्ष पूरे हो गए हैं। और यही वही अयोध्या है, यह वही भूमि है जो वर्षों तक रक्त रंजित रही है, जिसने अपने राम के लिए, अपने राजा के लिए, अपने आराध्य के लिए असहनीय प्रतीक्षा की है। दिल्ली हरियाणा राज्ये अथ पूर्ववर्तिनम् उत्तरप्रदेशं समेत्य समग्रे अपि उत्तरभारते घननिहारः भवेत् इत्येषा सूचना ऋतुविज्ञानविभागेन प्रकाशिता अस्ति। एतेन कारणेन नारङ्गवर्णीया सञ्चेतना प्रकाशितं गता। देशस्य अनेकेषु राज्येषु शीतप्रकोपः घननिहारः शीतलहरी च दृश्यमाना अस्ति। तावत् क्रिस्तीय नूतनवर्षस्य प्रथमे दिने अर्थात् अद्य देशस्य कतिपयभागेषु अल्पवृष्टेः अपि सम्भावना अस्ति। ततः च शैत्यं वर्धेत इत्यपि विभागेन संसूचितम्। उत्तर प्रदेश, दिल्ली, हरियाणा राज्यानि समेत्य अनेक राज्येषु शीतप्रकोपः नववर्षे अपि शीतनिहाराभ्याम् उपशमः नास्ति। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।